भक्तो भक्तिगुणावृते मुदमृता पूर्णे प्रसन्ने मन कुम्भे साम्बा तवाङ्घ्रिपल्लवयुगम् संस्थाप्य संवेत्फलम् सत्वं मन्त्रमुदीरयन् निजशरीरागार शुद्धिं वहन् प्रकटी प्रकटीकरोमि रुचिरम् कल्याणमापादयन् हरे श्रीनिवास आम्नायाम्बुधिमादरेण सुमनःसङ्घा समुद्यन् मनोमन्थानं दृढभक्तिरज्जुसहितं कृत्वा मथित्वा ततः सोमं कल्पतरुं सुपर्वसुरभिम् चिन्तामणिं धीमतां नित्यानन्दसुधां निरन्तररमा सौभाग्यमातन्वते प्राक्पुण्याचलमार्गदर्शितसुधा मूर्तिः प्रसन्नः शिवः सोमः सद्गणसेवितो मृगधरः पूर्णस्तमोमोचकः चेतः पुष्करलक्षितो भवति चेत् आनन्दपाथो निधिः प्रागल्भ्येण विजृम्भते सुमनसा वृत्तेस्तदा जायते धर्मो मे चतुरङ्घ्रिकः सुचरितः पापम् विनाश गतम् कामक्रोधमदादयो विगलिताः काला सुखाविष्कृताः ज्ञानानन्त्यमहौषधिः सुफलिताः कैवल्यनाथे सदा मान्ये मानसपुण्डरीकनगरे राजावतंसे स्थिते धीयन्त्रेण वचो घटेन कविताकुल्योपकुल्याक्रमै रानीतैश्च सदाशिवस्य चरिताम्भोराशिदिव्यामृतैः हृत्केदारयुताश्च भक्तिकलमा साफल्यमातन्वते दुर्भिक्षान् मम सेवकस्य भगवन् विश्वेश भीतिः कुतः हरिः ओ